विद्या ददाति विनयं विनयात् याति पात्रताम् पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। अयि विद्या विनय संवलिताः सर्व सौविध्य पात्रभूताः प्रिय संस्कृत प्रेमिणः वार्तावली वीक्षकाः च संस्कृत समाराधन क्रमे वार्तावल्याः नूतनम् अंकम् आदाय अहं गवीश द्विवेदी सर्वान् अपि अभिवादये। अहं लता वशिष्ठः चापि सर्वसुहृदः वीक्षकान् प्रति नमनाञ्जलिं प्रदर्श्य समेषां स्वागतं कुर्वती ज्ञापयामि यत् विद्याधनम् एव वस्तुतः सर्वधनेषु प्रधानं भवति। सत्यं विद्यया हि यशः धनं किञ्च सर्वमपि प्राप्यते। वार्तावल्याः एतस्मिन् अंके विद्या महिमा द्योतकं सुभाषितम् अत्र अवलोकयन्तु। विद्वान् प्रशस्यते लोके विद्वान् सर्वत्र गौरवम् विद्यया लभते सर्वं विद्या सर्वत्र पूज्यते। विद्वान व्यक्ति की संसार में प्रशंसा होती है और उसे सर्वत्र सम्मान प्राप्त होता है। विद्या के माध्यम से मनुष्य जीवन की समस्त आवश्यक वस्तुएं और उपलब्धियां प्राप्त कर सकता है। अतः विद्या सर्वत्र पूजनीय मानी जाती है। A learned person is praised throughout the world and receives honor everywhere. Through knowledge, a human being can attain all the essential necessities and achievements of life. Therefore, knowledge is considered worthy of worship in every place. सुष्ठु सुभाषितम् विद्यार्जनार्थं किं वा जागतिकघटनानाम् अभिज्ञानार्थं वार्तावल्यां चिन्तितः अस्ति प्रकल्पविशेषः। सः च अस्ति प्रवाही वार्ताक्रमः यत्र देश विदेशेषु घटिताः नानाविधाः समाचाराः प्रस्तूयन्ते अस्माभिः प्रवाहमय स्वरेण। राष्ट्रपति पदासीना द्रौपदी मुर्मु मध्य प्रदेशस्य यात्रावधौ चित्रकमित्रैः अथ सहरिया जनजातेः सदस्यैः साकं वार्तां कृतवती। तत्र हि असौ कमाण्ड् एण्ड् कण्ट्रोल् इत्येतस्य केन्द्रस्य निरीक्षणेन सममेव चित्रकाणां सुरक्षाविषये अपि सूचनां प्राप्तवती। ब्रिक्स देशानां राष्ट्रिय सुरक्षा परामर्शदः अथ सुरक्षाधिकारिणः प्रधानमन्त्रिणं नरेन्द्र मोदी वर्यं मिलितवन्तः। अत्रान्तरे प्रधानमन्त्री मोदी सुरक्षित समावेशि विश्वाय भारतीयोपक्रमस्य चर्चां कृतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः दक्षिण कोरिया देशस्य राष्ट्रपतिं ली जे म्योंग इत्येतं मिलितवान्। नेतृद्वयेन राजनीति जलपोत निर्माण व्यापार निवेश रक्षा संस्कृत्यादिषु विषयेषु सहयोगपरा चर्चा समाचरिता। उत्तराखण्ड राज्यस्य लिपुलेख मार्गेण भारत चीन सीम व्यापारक्रमः 6 वर्षाणाम् अनन्तरं पुनः समारब्धः। 6 भारतीय व्यापारिणां दलं तिब्बत क्षेत्रे प्रवेशं कृतवत्। वेनेजुएला देशे विनाशकारी भूकम्पनेन मृतकानां संख्या समेध्य भूयोऽपि 900मिता जाता। एतस्मिन् संकटकाले वेनेजुएला देशाय सततम् अन्ताराष्ट्रिय स्तरे सहायता प्रदीयमाना अस्ति। असम राज्यस्य गुवाहाटी नगरस्य नीलाचल पर्वते स्थितस्य कामाख्या देव्याः वार्षिकस्य रजस्वला कालस्य प्रतीकभूतम् एतत् मेलकं नारीशक्तेः अथ उर्वरतायाः उत्सवत्वेन आचर्यते। जागतिकघटनाः वीक्ष्य सम्प्रति क्रमः आसन्नः वृत्तप्रस्तुतिपरः उपनिषदाधृतं च वृत्तं राजते इह। ज्ञानग्रन्थानाम् उपनिषदां विस्तरः कीदृशः अस्ति कः च प्रकल्प विशेषः सम्प्रति आचरितं गतः इत्येतस्मिन् विषये ज्ञातुम् अवलोकयामः वृत्तम् एतत्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतं गमय। न वित्तेन तर्पणीयो मनुष्यः उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत इत्यादयः सम्प्रेरकाः सभ्यता समुद्योतकाः भारतीय प्रगतेः आधारस्वरूपाः हि एते मन्त्रभागाः
उपनिषद् ग्रन्थेषु सविस्तरं सन्ति समुपवर्णिताः। नवयुग निर्माणाय नवजीवनम् अस्ति आवश्यकम्। नवजीवन निर्माणाय एकादशोपनिषत्सु संकलितानि जीवनगतानि मूलतत्त्वानि एव सन्ति निस्संशयं समादरणीयानि। सनातनशास्त्राणां महत्त्वपूर्णेषु दार्शनिकाध्यात्मिकग्रन्थेषु अन्यतमाः मननविशिष्टाः हि एते एकादशोपनिषदः मानवमार्गं सप्रकर्षं प्रकाशयन्ति। संस्कृतभाषायां समुपनिबद्धानाम् उपनिषदां विस्तारः साम्प्रतमपि अधिविश्वं समाचर्यमाणः इति सविशेषमस्ति संस्कृतगौरवः। संस्कृते उपनिबद्धानाम् उपनिषदां नातिचिरमेव प्रथमं तावत् स्लोवाक् भाषायां कृतङ्गतः अनुवादः भारतीयसंस्कृतेः शास्त्राणां वा वैश्विकप्रभावं प्रदर्शयति। स्लोवाक लैंग्वेज में हमारे उपनिषदों का अनुवाद किया गया है। इन प्रयासों से भारतीय संस्कृति के वैश्विक प्रभाव का भी पता चलता है। हम सभी के लिए ये गर्व की बात है कि दुनिया भर में ऐसे करोड़ों लोग हैं जिनके हृदय में भारत बसता है। स्लोवाक् देशे स्लोवाक् एकेडमी ऑफ साइंसेस् इत्येतस्याः अकादम्याः अन्तर्गतं सञ्चाल्यमानस्य विश्वसाहित्यसंस्थानस्य निदेशकः डॉक्टर रॉबर्ट् गैफ्रिक् इत्येषः भारतस्य प्राचीनग्रन्थानाम् उपनिषदां स्लोवाक् भाषायां प्रायः 5 वर्षेषु अनुवादकार्यं सम्पादितवान्, येन स्लोवाक् पाठकेभ्यः एताः उपनिषदः सुलभाः सञ्जाताः। Of course, Upanishads are one of the most important books in in Sanskrit literature, and since we didn't have a Slovak translation of the texts, so I decided to translate it, because I was thinking that it's really such an important text that it should be also present in the Slovak language. प्रधानमन्त्री नरेन्द्र मोदी नातिचिरमेव सम्पादिते स्लोवाक् देशस्य यात्रावधौ डॉक्टर रॉबर्ट् गैफ्रिक् इत्येतं सम्मिल्य तदीयं महनीयम् अनुवादकार्यं प्रशंसितवान्। भारत के प्राचीन उपनिषदों का स्लोवाक भाषा में अनुवाद किया जाना हमारी सांस्कृतिक निकटता का उत्कृष्ट उदाहरण है। ऋषिकृतानां गूढरहस्य संवलितानां सर्वकालेषु प्रासंगिकानां वा उपनिषदां स्लोवाक् भाषायां कृतङ्गतम् एतत् अनुवादकार्यं नूनं हि जनमनांसि चरैवेति मा गृधः कस्य स्विद्धनम् इत्यादिभिः सन्देशैः सम्प्रेरयिष्यति इति भारतीय संस्कृतेः विस्तारभावः सनातन संस्कृतावलम्बिभ्यः अस्ति महान् गौरवास्पदः। लता वसिष्ठकृतं वार्तावली वृत्तं डीडी न्यूज़। MDH की देगी मिर्च का तड़का, अंग अंग फड़का। MDH की देगी मिर्च। यार कैसे ले पाएंगे घर? नहीं, आज गर्मी बहुत है ना? यस, बहुत ही ज्यादा। पापा, घर खरीदने की प्लानिंग इज नॉट इजी। विनी, लॉन्ग टर्म सेविंग्स का बेस्ट प्लान बताना। LIC प्रोटेक्शन प्लस प्लान। LIC और सेविंग्स? यस, इसमें इंश्योरेंस और फंड्स दोनों में इन्वेस्ट करके गोल्स के हिसाब से सम अश्योर्ड एडजस्ट कर सकते हो। LIC प्रोटेक्शन प्लस प्लान, फ्यूचर इंश्योर्ड, ग्रोथ अश्योर्ड। जरा सी हंसी दुलार जरा सा, जरा सी अंदर
छोले मसाले जहाँ जाए लिस्टें बनाए। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। ज्ञानागार रूपम ही सनातन साहित्यम। एतस्याः गीर्वाण भाषायाः समुपासकाः अपि विरलाः एव भवन्ति। नूनम् अधिविश्वं संस्कृतकार्ये संलग्नाः अनेके भाषाप्रेमिणः विद्यन्ते। तेषु एव केनडा देशतः समागतः अन्यतमः प्रबन्धनशास्त्राचार्यः, संस्कृतसेवकः, कार्यकर्ता च अस्ति एतस्मिन् पर्याये संवादातिथिः। आयान्तु अवलोकयामः संवादम् एतम्। नमो नमः वार्तावली दर्शकाः। भवन्तः जानन्ति एव यत् देशे विदेशेषु च संस्कृतभाषायाः प्रचारप्रसारादिकार्यम् अधुना सवेगं प्रवर्तमानमस्ति। तत्र अनेके कार्यकर्तारः संलग्नाः भवन्ति। केनडा देशात् तादृशः एव कश्चन कार्यकर्ता, संस्कृतप्रेमी, प्रबन्धनशास्त्रज्ञः च अस्मत् समक्षम् अद्य वार्तावल्याः संवादार्थं राजते। असौ अस्ति केनडा देशे संस्कृतभारत्याः संयोजकः हर्ष ठक्कर महोदयः। महोदय, एतस्मिन् संवादक्रमे हार्दिकं स्वागतं करोमि। नमो नमः। नमो नमः। सर्वेषामपि जीवनस्य वस्तुतः काचित् यात्रा भवति। वयं भवतः जीवनयात्राविषये ज्ञातुकामाः। मम संस्कृतप्रेम आरम्भः बाल्यकालात् इति चिन्तयामि। एवं जन्मनः पूर्वमेव। किमर्थम् इत्युक्ते मम अम्बा संस्कृतशिक्षिका आसीत्। इदानीं सा निवृत्ता, परन्तु तदा आरभ्य संस्कृतसम्बन्धः अस्ति एव। अनन्तरं बाल्यकाले पठनसमये अपि इतरप्रवृत्तिरूपेण संस्कृतपरीक्षाः लिखिताः मया। तदनन्तरं मम स्नातक इत्यादि पठनं तु अन्यविषयेषु, स्नातकपदवीं गणितविषये, अनन्तरं मम स्नातकोत्तर कम्प्यूटर् एप्लिकेशन् इत्युक्ते MCA कृतम्। अनन्तरं संस्कृतं किञ्चित् पृष्ठे जातं, परन्तु चिन्तनं तु अस्ति एव संस्कृतम् इच्छामि अपि इति। सौभाग्यवशात् यदा अहम् IIM अहमदाबाद् परिसरे MBA पठनासं, तस्मिन् समये मम एकः सह अध्यायी संस्कृतभारती कार्यकर्तारम् आहूतवान्। तत्र एव IIM अहमदाबाद् कैम्पस् परिसरे एव 10 दिनात्मकं शिबिरं चालितं। तत्र एव मम संस्कृतसम्भाषणयात्रा आरब्धा। तदासीत् 2008 वर्षे। अनन्तरं कार्यार्थम् अहं केनडादेशं गतवान्। सकुटुम्बं तत्र गतवन्तः। तस्मिन् समये समीपस्थ अमेरिकादेशे एकस्मिन् सप्ताहान्ते आवासीय शिबिरम् आयोजितं संस्कृतभारती अमेरिका देशपक्षतः। तत्र सकुटुम्बं भागं स्वीकृतवान्। तदासीत् 2010 वर्षे। तदा आरभ्य कुटुम्बस्य सम्पूर्णपरिवारस्य सम्भाषणसंस्कृतयात्रा आरब्धा। केनडा देशे कदा प्रभृति संस्कृतकार्यम् आरब्धम्? एतस्मिन् विषये भवान् ज्ञापयतु कृपया। मम गमनात् पूर्वमपि कार्यं प्रचलति इति किञ्चित् श्रुतवान् अहं, परन्तु औपचारिकरूपेण संस्कृतभारती केनडा पृथक् नान् प्राफिट् संस्था इति तु पञ्जीकृता 2014 मध्ये युगादिदिने औपचारिकरूपेण संस्था पञ्जीकृता। भवान् तु तत्र केनडा देशे संस्कृतभारती पक्षतः संयोजकः अस्ति। वस्तुतः संयोजकत्वेन भवता तत्र के प्रयासाः कृताः? प्रथमं तु एतदेव संस्था पञ्जीकरणं जातम्। अनन्तरं तत्र समाजस्य सहयोगः आसीत्, अतः वयं तत्र सर्वकारीयविद्यालयेषु निवेदितवन्तः। तत्र आसनेव पूर्वम् अन्तर्राष्ट्रीयभाषाप्रकल्पाः। तत्र कदाचित् मराठी, कदाचित् जर्मन्, पोलिश् इत्यादि भाषाणां पठनं पाठनं सप्ताहान्ते बालकानां कृते प्रचलति स्म। परन्तु संस्कृतविकल्परूपेण न आसीत्। तर्हि वयं सम्भूय निवेदितवन्तः संस्कृतमपि विकल्पः रूपेण विकल्पत्वेन भवेत्। तेषाम् एकरीत्या अङ्गीकारः आगतः। पुनः प्रश्नः उदितः, कः पाठयति? तत्र के पठन्ति अपि प्रश्नः आगतः। वयमेव उक्तवन्तः, अस्तु अस्माकं गणस्य इदानीं सामर्थ्यमस्ति,
संस्कृतभारती कार्यकर्तारः एव तत्र शिक्षकरूपेण निवेदनं प्रेषितवन्तः, तेषां चयनमपि जातम्। आरम्भे पील् स्कूल् बोर्ड् मध्ये 2016 मध्ये आगतं, 16-2000 वर्षे। अनन्तरं शनै टोरोण्टो स्कूल् बोर्ड् मध्ये, हाल्टन् डिस्ट्रिक्ट् स्कूल् बोर्ड् मध्ये सर्वत्र बालकानां कृते सप्ताहान्ते सर्वकारीयविद्यालयेषु संस्कृतं विकल्परूपेण आगतम्। इदानीमपि तत् प्रचलति। तत्र अन्यप्रश्नः उदितः, बालकानां कृते विद्यालयेषु सप्ताहान्ते प्रचलति, परन्तु बालकानां कृते पठनसामग्र्यः न सन्ति। तत्र वयं संस्कृतभारतीपक्षतः ग्रन्थालये गत्वा निवेदितवन्तः, संस्कृतपुस्तकानां वयं समर्पणमपि कर्तुम् इच्छामः, परन्तु तत्र विरोधः आगतः। संस्कृतं तत्र विकल्पमेव नास्ति, केटेगरी मध्ये नास्ति एव, कथं वयं स्वीकुर्मः? तर्हि कार्यकर्तारः मिलित्वा चिन्तितवन्तः, एकरीत्या एषः तु अवसरः, यद्यपि समस्या, तस्य परिहाराय संस्कृतभारतीगणेन प्रायशः विश्वस्य प्रथमः चलपुस्तकालयः स्थापितः। तत्र कान्सुलेट् जनरल् जनानां सर्वकारस्य, भारतसर्वकारस्य अपि साहाय्यं सम्यक् कृतं। अपि संस्कृत ऑन व्हील्स नाम्ना यत् सत्यं, संस्कृत ऑन व्हील्स्, वर्ल्ड्स् फस्ट् मोबैल् संस्कृत लैब्ररी कम् एक्सिबिशन् इति वयं वदामः। कोविड् समये तस्य वर्धनमपि जातम्, अनन्तरं कान्सुलेट् जनरल् इति गणेन साहाय्येन लोकार्पितमपि जातम्। आन्लैन् जनाः आगत्य संस्कृतं क्रास्वर्ड् यत् सम्भाषणसन्देशे आगच्छति, तत्र तस्य डिजिटैस् वर्जन् आन्लैन् कुर्वन्ति। तत्र नाम अस्ति पदरञ्जिनी। अन्य एकः अस्ति ओके संस्कृतं, वयं वदामः आन्लैन् किड्स् संस्कृतं। तर्हि तत्रत्य बालकानां कृते आन्लैन् पाठनं प्रचलति, ओके संस्कृतम्। अन्य एकः बहुपूर्वं कोविड् समये आरब्धः शुभावार्ता, पॉजिटिव् न्यूस्, संस्कृतेन भारतस्य अस्माकं संस्कृतिविषये सम्यक् किम् अस्ति तस्य निरूपणं वेब् सीरीस् रूपेण आरब्धं शुभावार्ता। अपि च अस्ति एकः बहु बृहत् प्राजेक्ट् इदानीं प्रचलति, तस्य आरम्भः तु IIT रूर्की संस्कृत क्लब् गणेन सह मिलित्वा जातः। तस्य नाम अस्ति प्रोजेक्ट् 100। यद्यपि 100 इत्युक्ते 100, वयं चिन्तयामः 100+ डिजिटल् गेम् इत्यादि भवतु बालकानां कृते। वयम् इदानीं पश्यामः, न केवलं बालकाः परन्तु प्रौढाः अपि बहु आनन्देन संस्कृतक्रीडाः क्रीडितुम् इच्छन्ति। आन्लैन् भवतु, यथा सोपानसर्प्, स्नेक् एण्ड् लैडर्, बालकाः सामान्यतया क्रीडन्ति, वयं सोपानसर्प् संस्कृतेन डिजिटैस् कृतवन्तः। तत्र बहु सम्यक् कार्यं प्रचलति इदानीं प्रोजेक्ट् 100 नाम्ना। सम्पूर्णविश्वतः वयं साहाय्यं प्राप्नुमः। केचन गिट्हब् मध्ये डिजिटल् साफ्ट्वेर् निर्माणं तत्र ओपन् सोर्स् नाम्ना भवति, गिट्हब् मध्ये स्पान्सर् अपि कुर्वन्ति इदानीं। यद्यपि किञ्चित् लघु एव, परन्तु प्रतिमासं तेषां सहयोगः भवति। प्रोजेक्ट् 100 तत्र बहु अधिक पोटेन्शियल् अपि अस्ति। संस्कृतभारती केनडा गणस्य चिन्तनम् अस्ति, इतोपि अग्रे नयामः प्रोजेक्ट् 100 इति। निश्चयेन इतोपि कार्यक्रमाः भवेयुः एव अग्रेपि। एतस्मिन्नेव क्रमे ज्ञातुकामः, भवान् तत्र केनडा देशे अपि प्रवासमपि करोति संस्कृतकार्यार्थं। ततः वस्तुतः संस्कृतप्रेमिणाम् अथवा ये पठितुकामाः भवन्ति तेषां के प्रतिस्पन्दाः भवन्ति? तत्र सर्वत्र यत्र अहं गच्छामि बहु आदरः अस्ति एव। भारतीयमूलाः तु निश्चयेन न केवलं मातृभाषा पठनपाठनम् इच्छन्ति बालकानां कृते, परन्तु संस्कृतमपि बालकाः पठन्तु वदन्तु इति उत्साहेन निश्चयेन योजयन्ति स्वकीयबालकान्। न केवलं बालकाः, प्रौढाः अपि कदाचित् भगवद्गीता पठनं सरलं भवतु इति नाम्ना, अथवा शास्त्राणां पठनम्, अथवा आरोग्यार्थम् आयुर्वेदम् इति सर्वम् इच्छन्ति एव। तर्हि बहु आदरः, सर्वत्र बहु आवकारः इति एव अहं पश्यामि। जनाः इच्छन्ति इतोपि अधिकाधिक सरलतया ते सम्भाषणं
पठितुं सम्भाषणेन अग्रे शास्त्रपर्यन्तं गन्तुं शक्नुवन्ति इति कथञ्चित् वयं कुर्मः। कदाचित् न्यूनता अस्ति कार्यकर्तॄणां, जनाः तु इच्छन्ति, डिमाण्ड् तु अस्ति, परन्तु सप्लै निमित्तं संस्कृतभारतीपक्षतः इतोपि साधनीयं कार्यमस्ति तत्र। अस्तु महोदय, एतस्मै संस्कृतमयसंवादार्थं विशेषरूपेण सङ्घटनकार्याद्धृतं संवादार्थं भवान् अस्मभ्यं समयं कल्पितवान्। तदर्थं वार्तावलीगणपक्षतः दूरदर्शनसमाचारपक्षतः च भवते हार्दिकान् धन्यवादान् व्याहरामि। नमो नमः। नमो नमः, धन्यवादाः, मम सौभाग्यम्। खाने में मेरी क्वीन के लिए क्या है? किंग मटर पनीर, किंग बैगन भरता, किंग वेज पुलाव, किंग पालक पनीर कोफ्ता। ये सब किंग क्यों? क्योंकि ये सब बना है MDH किचन किंग से आपका बॉस। MDH किचन किंग, असली किचन किंग। MDH। हाँ बोल बेटा करण। क्या? जिंदगी की रोज की दौड़ में हम अक्सर चीजें भूल जाते हैं। अंकल। पर अच्छा लगता है जब कोई आपका ख्याल रखता है, जैसे कि RBI ख्याल रखता है आपके अनक्लेम डिपॉजिट्स का। अनक्लेम डिपॉजिट मतलब? वो बैंक खाते जिसमें 10 साल या उससे अधिक से कोई लेन देन न हुआ हो। ऐसे खाते RBI के DEA फंड में चले जाते हैं। अपने बैंक के किसी भी शाखा में जाकर अपना KYC अपडेट कराइए और अपना अनक्लेम डिपॉजिट वापस पाए। RBI कहता है जानकार बनिए, सतर्क रहिए। पढ़ता है, खेलता है, झूलता उछलता है, दौड़ता कभी कभी दौड़ कराता है, आगे आगे बढ़ता है इंडिया, अमूल दूध पीता है इंडिया। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बनाएं। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। दर्शकाः, वार्तावल्यां प्रस्तुतिक्रमः सम्प्रति संस्कृतसङ्गीतनिर्झर्याः। अवश्यम् अविलम्बम् अवलोकयामः मनोमोदकरीं प्रस्तुतिम् एताम्। गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यम्, मनसि लसतु मम नित्यम्, मम तापमपाकुरु देव, मम पापमपाकुरु देव। जलजनयन विधिनमुचिहरणमुख विनुतपदपद्मा, मम तापमपाकुरु देव, मम पापमपाकुरु देव, मम तापमपाकुरु देव, मम पापमपाकुरु देव। भुजगशयन भव मदन जनक मम जनन मरण भयहारी, मम तापमपाकुरु देव, मम पापमपाकुरु देव, मम तापमपाकुरु देव, मम पापमपाकुरु देव। ससङ्गीतं संस्कृतगानं श्रुत्वा मदीयं मनः निर्मलं प्रसन्नं च भवति। भवताम् एतस्मिन् विषये किमस्ति प्रतिक्रियारूपं कथ्यम्? न केवलं संस्कृतगानविषये अपितु समग्रम् अङ्कमाधृत्य कृपया प्रतिक्रियाः प्रदर्श्यमानेषु सङ्केतस्थलेषु प्रेषयन्तु भवन्तः। निश्चयेन गताङ्कार्थं भवद्भिः याः प्रतिक्रियाः प्रेषिताः तासां बलेन एव उत्साहान्विताः स्मः वयम्। अग्रे अपि अयम् उत्साहः स्यात् इत्थमेव कामयमानाः अस्य अङ्कस्य विरामानुमतिं प्रार्थयामः। नमो नमः। भवेत् तावत् शुभं मङ्गलं च। भक्तवर्यं इह भूरि करुणया पाहि भारती तीर्थं, मम तापमपाकुरु देव, मम पापमपाकुरु देव,
पा गुरुदेवा मम पाप मपा गुरुदेवा मम ताप मपा गुरुदेवा मम पाप मपा गुरुदेवा मम ताप